शैले शैलेन माणिक्यं मौक्तिकन्न गजे गजे साधवो नहि सर्वत्र चन्दनन्न वने वने। अयि सुरभारती समुपासकाः संस्कृतानुरागिणः प्रियाः श्रोतारः नमस्कारः। संस्कृतसाप्ताहिकी इत्येतस्मिन् कार्यक्रमे भवतां सर्वेषां हार्दिकं स्वागतम् अभिनन्दनं च। अहं रचाझा कार्यक्रमस्य उद्घोषिका उपस्थितास्मि नूतनमङ्कम् आदाय। आगच्छन्तु सर्वप्रथमं शृण्मः पुरुषोत्तम शर्मणा प्रस्तुतम् अद्यतनं सुभाषितम्। चन्दनं शीतलं लोके चन्दनादपि चन्द्रमा चन्द्रचन्दनयोर्मध्ये शीतला साधु संगतिः। अर्थात संसार में चंदन को शीतल माना जाता है, लेकिन चंद्रमा चंदन से भी शीतल होता है। अच्छे मित्रों का साथ चंद्र और चंदन दोनों की तुलना में अधिक शीतलता देने वाला होता है। अहो सुन्दरम्। प्रियमित्राणि, अग्रेसरामः सम्प्रति प्रसङ्गप्रभागं प्रति, यत्र सुमधुरस्वरेण गायति अस्मदीयः सहयोगी नरेन्द्रदत्त सेमवालः। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम्। कर्णप्रिया सुमधुरा वाणी। श्रोतारः, सप्ताहस्य प्रमुखाः वार्ताः आदाय उपस्थिता अस्ति मुदिता वेतालः। आगच्छन्तु जानीमः साप्ताहिकी वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अन्ताराष्ट्रिय योग दिवसावसरे आन्ध्रप्रदेशस्य विशाखापत्तनम स्थले योग दिवस कार्यक्रमे सहभागम् अकरोत्। अत्रावसरे जगति नैके कार्यक्रमाः समायोजिताः। राष्ट्रपतिः द्रौपदी मुर्मुः शुक्रवासरे जून 20 दिनाङ्के उत्तराखण्डस्य देहरादून नगरे विविध परियोजनानाम् उद्घाटनं शिलान्यासं च कृतवती। अयं कार्यक्रमः देहरादून स्थिते राष्ट्रपति निकेतने आयोजितः। ईरान इस्राएल देशयोः मध्ये प्रवर्तमानेन संघर्षेण जनाः दुष्प्रभाविताः सन्ति। अस्मिन् युद्धे देशद्वयेन प्रखरास्त्रप्रयोगो विहितः, येन शताधिकाः जनाः मृताः। भारतीय अंतरिक्ष यात्रिणे शुभांशु शुक्ला इत्यस्मै अन्ताराष्ट्रिय अंतरिक्ष केन्द्रं नीयमानं एक्सियोम 4 मिशन इति अभियानं पुनः स्थगितम्। संशोधित कार्यक्रमस्य अनुसारम् एतत् अभियानं रविवासरे जून 22 निश्चितम् आसीत्। क्रिकेट क्रीडायां भारत इंग्लैंड दलयोः मध्ये तेंदुलकर एंडरसन ट्रॉफी इति निकष श्रृंखला शुक्रवासरे आरब्धा। श्रृंखलायाः प्रथमा स्पर्धा लीड्स इत्यत्र अनुवर्तमाना वर्तते। धन्यवादः। अयि संस्कृत सेवारताः प्रियाः श्रोतारः, साप्ताहिकी वार्तानन्तरं पुनः उपस्थिताहं ज्ञानविज्ञान प्रभागान्तर्गतम् एकं साक्षात्कारमादाय। अद्य अस्माभिः सह उपस्थितो अस्ति अस्माकं सहयोगिन्या निधि झा इत्यनया सह भारतीय ज्ञान परम्परायाः राष्ट्रीय समन्वयकाः प्रोफेसर गंटी सूर्य नारायण मूर्तिवर्यः। अभिवादये। अद्य ज्ञानविज्ञान प्रभागे उपतिष्ठन्ते भारतीय ज्ञान परम्परायाः राष्ट्रीय समन्वयकाः प्रोफेसर गंटी सूर्यनारायण मूर्तिः महाभागाः। महोदय, भवान् भारतीय प्रौद्योगिकी संस्थान इंदौर मध्ये जैव विज्ञान जीव चिकित्सा अभियांत्रिकी विभागे आचार्य पदं वहति। भवतां प्रणति पुरस्सरम् इयमहं निधि झाः स्वागतं व्याहरामि। नमो नमः, सर्वेभ्यो नमो नमः। राष्ट्रीय शिक्षा नीतिः 2020 भारतीय ज्ञान परंपरां प्रोत्साहयति। अतः भारतीय ज्ञान परंपरायाः भारतीय शिक्षा व्यवस्थया सह संयोजनाय के च उपायाः स्वीकृताः?
बहु मुख्यप्रश्नः अस्ति एतत्। वयं 2047 मध्ये एतद् वदामः खलु विकसित भारत भवतु इति अस्माकं भारतदेशस्य सङ्कल्पः अस्ति। तस्य वयं तत् सम्पादयितुं कार्यं करिष्यामश्चेत् तत् पूर्वमेव अस्माकं भारतीय यत् शिक्षापद्धतिः अस्ति तत्तु भारतीयं शिक्षापद्धतिः इति करणीया। इण्डियन् एजुकेशन् सिस्टम् मस्ट् बि कन्वर्टेड् टु इण्डियनैस्ड् एजुकेशन् सिस्टम्। बौद्धिक आत्मनिर्भरता अपि भवेयुः। तस्य प्रणाली यदि वयं पश्यामश्चेत् वयं वदामः मैकॉले मिनेट् इत्यस्य सर्वम् अस्ति 1835 मध्ये आङ्ग्लमाध्यमेन एजुकेशन् सर्वम् अभवत् इति। तस्य परिवर्तनं करणार्थम् आगामि 10 वर्षेषु वयं प्रयत्नं करिष्यामश्चेत् अस्माकं भारतीयं शिक्षापद्धतिः भविष्यति। तत्र तत्कृते किं कार्यं वयम् इदानीं कर्तुं शक्नुमः तद्विषये चिन्तां करिष्यामश्चेत् प्रथमं तु पाठ्यपुस्तकानि। तत्र पाठ्यपुस्तकमध्ये किमपि अस्माकम् एतत् ये विषयान् वयम् इदानीं बोधयन् आसन् तत्र भारतीयचिन्तनं किमस्ति, के भारतीयाः तद्विषये चिन्तनं कृतवन्तः, तस् विषयस्य इदानीम् आगामि वर्षेभ्यः भविष्यत् समस्या यत् किमपि तस्य आगमिष्यति तस्य परिष्कारं कथं भारतीयज्ञानम् उपयुज्य वयं कर्तुं शक्नुमः, तद् एतानि विषयानि तत्र स्थापनीयाः अस्माकं पाठ्यपुस्तकेषु। तत्र किं भविष्यति, भारतीयचिन्तनस्य एतत् भविष्यति, तत्र इन्कार्पोरेट् भविष्यति एजुकेशन् सिस्टम् मध्ये। अनन्तरं तत्तु स्कूल् एजुकेशन् मध्ये। अनन्तरं यदि वयं भारतीयज्ञानपरम्परा वदामश्चेत् तत्र 3 विषयानि मुख्यविषयानि सन्ति। प्रथमं तु प्रिसर्वेशन्, तस्य रक्षणं करणीयं। मैनुस्क्रिप्ट् पाण्डुलिपि रक्षणं तत् सर्वं तु एकं विषयः अस्ति। तत्र मुख्यविषयः अस्ति भारतीयदृष्टिः यत् अस्ति तदपि तस्यापि रक्षणीया। द्वितीयं तु अस्माकं यद् ज्ञानमस्ति तस्य ट्रान्स्मिशन् अपि करणीयं। ट्रान्स्मिशन् यदि करणीया चेत् भूत वर्तमान भविष्यत् कालं मध्ये धारारूपेण प्रवाहति चेदेव जीवन्तज्ञानपरम्परा इति वदितुं शक्नुमः। अतः शिक्षा विभागे वयम् एतत् सर्वं तत्र स्थापयामश्चेत् एतत् निरन्तरधाराप्रवाहं भविष्यति। तृतीयमुख्यांशमस्ति क्रियेशन् तु एकं, ट्रान्स्मिशन् तु एकं। जीवनस्रवन्ति यदि ज्ञानधारा तस्य स्रवन्ति चेत् तत्र नूतन आविष्कारः, नूतन नवाचारः, नालेज् क्रियेशन् यत् वदामः तदपि मुख्यांशः। अतः एव एतानि 3 विषयानि सन्ति। प्रथमं रक्षणं, द्वितीयं सम्प्रेषणं, तृतीयं तु नूतन आविष्कारणम्। एतानि 3 विषयानि तत्र स्थापनीयानि। रक्षणं ट्रान्स्मिशन् तु वयं स्कूल् मध्ये एजुकेशन् मध्ये करिष्यामः, किन्तु हायर् एजुकेशन् मध्ये क्रियेशन्, नालेज् क्रियेशन् अपि करणीया। अतः ये छात्राः इदानीम् एजुकेशन् सिस्टम् मध्ये अस्ति तेषां कृते वयम् अस्माकं भारतीयज्ञानपरम्परा मध्ये यदि तत् कृते स्पेसिफिक् कोर्सेस् एतत् सर्वाणि रचयित्वा तत्र सम्प्रेषयिष्यामः चेत् ते तान् अधीत्य उभयोः वेस्टर्न् एजुकेशन् सिस्टम् यदस्ति तदपि ज्ञास्यन्ति। अनन्तरम् अस्माकं भारतीयपद्धतिः यदस्ति, भारतीयचिन्तनं किमस्ति तद्विषये अपि ते अवगन्तुं शक्नुवन्ति। ते अवगच्छन्ति चेत् तेषां कृते एव केपबिलिटी उद्दीपनं भवति। किमर्थं चेत् ते उभयोः विषयोः जानन्ति, वेस्टर्न् चिन्तनं किमस्ति, अस्माकं भारतीयचिन्तनं किमस्ति तद्विषये जानन्ति चेत् कैरियर मध्ये अपि कॉम्पिटिटिव एड्ज् अपि लभति। अनन्तरं रिसर्च् मध्ये अपि नूतन नवाचारः कर्तुं ते शक्यन्ते, नूतन दृष्टिकोणम् आगच्छति खलु। अतः चिन्तयतु कोऽपि अर्थशास्त्र कोऽपि पठिष्यन्ति इदानीम् एजुकेशन् सिस्टम् मध्ये एकोनामिक् थियरीस् एतत् सर्वं पठिष्यन्ति, किन्तु तत्र भारतीयचिन्तनं किम् एतदपि अवगच्छन्ति चेत् अस्माकं भारते आर्थिकविषये किं चिन्तनमस्ति एतत् सर्वं ते उपयुज्य अस्माकं भारते इदानीं तत्र आल्टर्नेटिव् मॉडल फॉर डेवलपमेंट अपि ते दातुं शक्नुवन्ति। अतः तादृशम् एवं करणीयम्। स्कूल एजुकेशन, हायर एजुकेशन, रिसर्च सपोर्ट् अपि करणीयम्। नॉलेज प्रिजर्वेशन, ट्रांसमिशन एंड क्रिएशन। अस्तु महोदय, बहु समीचीनम्। अस्मिन्नेव क्रमे द्वितीयः प्रश्नः, भारतीय ज्ञानपरम्परायाः का दृष्टिः? कथं लौकिकाः सामान्याः जनाः इमां परम्पराम् अवगत्य कार्योन्मुखाः भवितुम् अर्हन्ति? भारतीय ज्ञानपरम्परा तु अस्माकं हृदये तु सर्वदा तिष्ठति, तथा अस्माकं मनसि हृदये सर्वदा तिष्ठति। तस्य उद्दीपनमेव करणीया। अतः सामान्यजनाः भवतु, विद्वांसाः अपि भवतु,
तेषां मनसि हृदये भारतीयज्ञानपरम्परा सदा एव भविष्यति अपि च। अतः किं तस्य उद्दीपनं कथं करणीयम् इति अस्ति चेत् प्रश्नः अस्ति चेत् तत्र वयं प्रथमं तु ते अवगच्छन्ति चेत् अस्माकं भारतदेशे के विषयाः सन्ति, तत्र थिङ्कर्स् के विशेषज्ञाः अभवन्तः, तत्सर्वं ग्रन्थाः के सन्ति, एतत् सर्वाणि ते अधिगच्छन्ति चेत्, किञ्चित् अवगच्छन्ति चेत् ते कल्चरल् प्रैड् इति वदामः खलु, तदपि आगमिष्यति। तद् आगमिष्यति चेत् केचन जनाः ग्रन्थान् अधीत्य निपुणाः भविष्यन्ति। अतः तादृशजनाः एकं तु विशेषज्ञाः वयं निर्मातुं शक्नुमः। सामान्यजनाः कृते प्रथमं तु यद् आचरणे ज्ञानं नास्ति तत्तु तस्य उपयोगं तु किमपि नास्ति खलु। भारतीयज्ञानपरम्परायाः मुख्यविशेषः एतदस्ति, अस्माकम् आचरणे वयं पश्यामश्चेत् जीवनविधाने, आहारविहारशैल्यां, व्यवहारशैल्यां, तत्र सर्वं यदि वयं पश्यामश्चेत् भारतीयज्ञानपरम्परा तत्रैव अस्ति। अतः तस्य अस्माकं यत् वयोवृद्धाः ये आचारविचारान् एतत् अवदन्तः तान् वयं पालयिष्यामश्चेत्, अस्माकं प्रतिदिनम् उद्बोधयिष्यामश्चेत्, अस्माकं कथा किमस्ति, गृहे के आचाराः सन्ति, सर्वत्र एतादृशानि सामान्यजीवने अस्माकम् उत्सवाः के सन्ति, तस्य कथम् एतत् परिपालनं करणीयम्, एतत् सर्वमस्ति चेत् परिपालयन्ति चेदेव भारतीयज्ञानपरम्परा निरन्तरं प्रवहन्ति। बहु समीचीनं। संस्कृतविद्यार्थिनः अथवा संस्कृतज्ञाः भारतीयज्ञानपरम्परायाः प्रचारं च समर्थयितुं तस्यां दिशि कार्यं कर्तुं स्वज्ञानं कौशलं च कथम् उपयोक्तुं शक्नुवन्ति? भारतीयज्ञानपरम्परा अस्माकं भारतीयभाषासु एव अस्ति। सत्यं। संस्कृते भवतु, तमिळं भवतु, पाळि प्राकृत् भवतु, तेलुगु भवतु, ओडिया भवतु, अस्सामीस् भवतु, नागामीस् भवतु, सर्व भारतीयभाषासु एव अस्ति एतत्। अतः यत्कोऽपि भारतीयभाषाः जानन्ति मुख्यतः संस्कृतं। किमर्थं चेत् तत्र बहु संस्कृतवाङ्मये यदस्ति तत्तु बृहत् वाङ्मयमस्ति, तद् वयं सर्वं जानीमः। अतः ये जनाः संस्कृतज्ञाः सन्ति एतत् बृहत् वाङ्मयं तु एक्सेस् कर्तुं शक्नुवन्ति। अतः ते तस्य अधीत्य सामान्यजनेषु इदानीं किं भविष्यति, अस्माकं मेकाले एजुकेशन् सिस्टम् एतत् कान्सिक्वेन्स् एतदस्ति, रूट्स् कट् अभवत्, तस्य कर्तनम् अभवत्। संस्कृत यत् मूलाः सन्ति अस्माकं ज्ञानपरम्परायाः शिक्षापद्धत्या तस्य कर्तनं ते कृतवन्तः। तस्य योजयिष्यामश्चेत् प्रैमरी रेफरेन्सेस् यद् अस्माकं ग्रन्थाः सन्ति तत्र सर्वम् अधीत्य जनाः सम्यक् रीत्या भारतीयदृष्टिम् अग्रे सारयितुं शक्नुवन्ति। तत्र संस्कृतग्रन्थाः ये सन्ति, बृहत् वाङ्मयं तु संस्कृते अस्ति, तस्य वाङ्मयं जनसामान्यम्, अनन्तरं ये विद्वांसाः मॉडर्न् एजुकेशन् मध्ये इदानीं रिसर्च् कुर्वन्ति तेषां कृते संस्कृतज्ञाः गत्वा सेतुबन्धरूपेण कार्यं करोति चेत् अस्माकं ज्ञानपरम्पराम् अग्रे सारयितुं निश्चयेन सुलभतया वयं कर्तुं शक्नुमः। अतः तत्र प्रचारं तु ते कर्तुं संस्कृतज्ञाः करिष्यन्ति चेत् किम् अस्ति एतद् विषयं जनसामान्यं भवति इदानीमेव पूर्वमेव पृच्छन्ति खलु, जनसामान्य कथम् एतत् परिपालनं कर्तुं शक्नुवन्ति। संस्कृतज्ञाः एतान् विषयान् बहिर् आनेत्वा ते प्रसारं करोति चेत् ये जनाः सैकालजि मध्ये पठिष्यन्ति तेषां समीपे एतत् पार्श्वे एतत् स्थापयन्ति चेत् एतानि विषयानि सर्वत्र प्रसारणं भूत्वा अस्माकं भारतीयदृष्टिः, परम्परा, ज्ञानपरम्परा अग्रे गत्वा इदानीं यत् किमपि प्राब्लम्स् सन्ति तस्य समाधानम् अपि कर्तुं शक्यन्ते। एवं महोदय, भवन्तः स्वकीयम् अमूल्यमपि नैजं समयं कल्पितवन्तः, एतदर्थं धन्यतावचांसि आविष्क्रियते सप्रश्रयम्। नमस्ते, नमो नमः, धन्यवादः। धन्यवादः। अयि श्रोतारः, अधुना क्रमो वर्तते संस्कृत दिग्दर्शनस्य। अस्मिन् प्रभागे अस्माकं सहयोगिनी साधना शर्मा संस्कृतस्य प्रवर्धनाय जगति अनुष्ठिताः संस्कृतभाषायाः तत्सम्बन्धितानां च वार्ताः प्रस्तौति।
कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य दर्शन विभागाध्यक्षस्य डॉक्टर धीरज कुमार पाण्डेयस्य कृतेः पारिभाषिक शब्द स्वारस्यम् इत्यस्य चयनं संस्कृते साहित्य अकादमी युव पुरस्कारस्य कृते जातम्। केन्द्रीय संस्कृत विश्वविद्यालयस्य लखनऊ परिसरेण योगं प्रति जागरूकतायै शोभायात्रा कृता। श्री सोमनाथ संस्कृत विश्वविद्यालयस्य प्राच्य विद्या संशोधन एवं प्रशिक्षण केन्द्रं केन्द्रीय संस्कृत विश्वविद्यालयेन सह लिपि एवं पाण्डुलिपि विज्ञान विषये 10 दिवसीयां कार्यशालां कृतवत्। अयि श्रोतृवृन्दाः चलामस्तावत् बालश्रोतृभ्यः समर्पिते अग्रिमे बालवल्लरी प्रभागे, यत्र अस्माकं सहयोगिनी सुषमा कुमारी बालानां मनोरञ्जनाय ज्ञानवर्धनाय च एकां कथां प्रस्तौति। अहो बालाः, अद्य अहम् एकां नैतिककथां श्रावयामि। शीर्षकः अस्ति मूर्खस्य दण्डः। अतीते काले एकस्मिन् ग्रामे एकः मूर्खः ब्राह्मणः निवसति स्म। सः नित्यं मन्दबुद्धिः आसीत्। एकदा सः चिन्तयामास, अहं धनं प्राप्तुं नगरं गमिष्यामि। नगरं प्रति गच्छन् सः एकं सुवर्णमयं हारं मार्गे दृष्टवान्। सः अत्यन्तं प्रसन्नः अभवत्। हारं स्वीकृत्य सः स्वगृहं प्रत्यागतः। किञ्चित् काले अनन्तरं तस्मिन् नगरे एकस्य राजा अस्मिन् हारस्य चौर्यं ज्ञातवान्। सः सैनिकान् आज्ञान् दत्तवान् यत् यः एषं हारं चोरयेत् तं शोधयित्वा मम समीपम् आनयत। सैनिकाः ग्रामम् आगत्य सर्वान् गृहे अन्वेषणं कृतवन्तः। ते ब्राह्मणस्य गृहे हारं दृष्टवन्तः। तं गृहीत्वा राजसमक्षं नेतुम् आरब्धवन्तः। राजा कोपेन उवाच, कथं त्वम् एषं हारं चोरयामास? ब्राह्मणः भयभीतः अभवत्। सः अवदत्, महाराज, अहं हारं मार्गे दृष्टवान्। चोरेण पतितं भवेत्। अहं तं गृहीत्वा स्वगृहम् आगतः। अहं चोरः नास्मि। राजा चिन्तयामास, अयं मूर्खः अस्ति। सः हारं स्वगृहम् आनयित्वा मूर्खतां दर्शितवान्। चोरोऽपि नास्ति, किन्तु एषः दण्डार्हः एव। राजा तं मूर्ख ब्राह्मणं क्षमयामास, किन्तु एकं पाठम् अपि दत्तवान्। यदि कश्चन मूल्यवान् वस्तु मार्गे दृष्टवेत् तत् स्वयं न ग्राह्यं, राजदूतं सूचयेत्, अन्यथा सः स्वयमेव सङ्कटं करिष्यति। ब्राह्मणः शर्मं प्राप्त्वा नगरात् बहिः गत्वा साधु जीवनं यापयामास। नैतिक शिक्षा अस्ति यत् मूर्खस्य कर्म फलदायकं न भवति। यः मूल्यवान् वस्तुं विना चिन्तनं गृह्णाति सः स्वयमेव सङ्कटम् आनयति इति। प्रियाः सहृदयाः श्रोतारः, इदानीम् अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतम् इति, यस्मिन् प्रभागे नानाविधवाक्यानि ऐक्यभावयुतासु भाषासु प्रस्तौति अस्माकं सहयोगी दीपक सौलंकी। अनुशासन लक्ष्य और सफलता के मध्य सेतु के रूप में कार्य करता है। हिंदी। अनुशासनं लक्ष्यस्य सिद्धेः च मध्ये सेतु रूपेण कार्यं करोति। संस्कृत। अनुशासन એ લક્ષ્યો અને સફળતા વચ્ચેનો સેતુ છે। ગુજરાતી। শৃঙ্খলা হলো লক্ষ্য এবং অর্জনের মধ্য সেতুবন্ধ। বাংলা। अनुशासन लक्ष्यर उपलब्धि बीच को पुल हो। नेपाली। క్రమశిక్షణ అనేది లక్ష్యాలకు సాధనకు మధ్య వంతెన। तेलुगु। श्रद्धा अंधविश्वास नहीं बल्कि बिना किसी शंका के विश्वास है। हिंदी। श्रद्धा अंधविश्वासः नास्ति अपितु शंकारहितः विश्वासः अस्ति। संस्कृत। श्रद्धा ए आंधी मान्यता નથી પરંતુ આરક્ષણ વગરનો વિશ્વાસ છે। ગુજરાતી। বিশ্বাস প্রমাণ ঝাড়া বিশ্বাস নয়, বরং সংরক্ষণ ঝাড়া বিশ্বাস। बांग्ला। विश्वास भने को प्रमाण बिना को विश्वास होय न, तर शंका बिना को विश्वास हो। नेपाली। विश्वास मंटे रुजुवु लेनी नम्मकम कादु, संदेहम लेनी नम्मकम। तेलुगु। अहो सम्यक् भवते साधुवादाः। प्रियाः श्रोतारः, आगता गमनवेला अधुना।
किन्तु आगामि सप्ताहे पुनर्मेलिष्यामः इति अस्ति मे वचनम्। तावत्पर्यन्तं भवन्तः सर्वे स्वीय जिज्ञासां प्रतिपुष्टि प्रक्रियाम् अस्मभ्यं प्रेषितुं शक्नुवन्ति। अस्माकम् ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com इति। नमो नमः।